श्री राम राम रघुनाथ राम राम, श्री राम राम भरताग्रज राम राम, श्री राम राम रणकर्कश राम राम, श्री राम राम राम। भक्ताः वार्तावली प्रियदर्शकाः, वार्तावल्याः चतुर्सहस्रतमवर्षस्य अथ वार्तावल्याः सपादचतुर् भवतां सर्वेषामपि द्विवेदी। अहं आंग्ल नववर्षस्य शुभकामनाः प्रकटये सर्वान् सुहृद दर्शकान् अभिवादये। दर्शकाः वार्तावल्याः एतस्मिन् अभिनवे अंके यथा सुभाषितं, प्रवाहि वार्ताः, वृत्तविशेषं, विशेषसंवादम् अथ संगीतनिर्झरीम् अपि प्रस्तोष्यामः। भवन्तः सर्वेपि जानन्ति यत् अस्माकं सन्तः देशस्य एकमात्रं साप्ताहिकं वार्तावली कार्यक्रमं पश्यन्तु। क्रमानुसारम् आस्वादयन्तु च एतदङ्कीयं सुभाषितम्। ज्येष्ठत्वं मन्मनानैव गुणैर्ज्येष्ठत्वमुच्यते, गुणात् गुरुत्वमायाते, दुग्धं दधिघृतं क्रमात्। जन्म से नहीं होती है, महानता मनुष्य को उसके गुणों से प्राप्त होती है। दूध से गुरुतर होकर क्रमशः दही और फिर दही से घी बनता है। Greatness doesn't come by birth. Greatness is decided by the qualities of a person. Just as milk transforms into curd and curd into ghee, adding further value. जीवनं गुणाः च आचरणेन परिशुद्धाः भवन्ति, अनुभवस्य च माहात्म्यं भवति। सत्यम्, अनुभवाधारेण कालक्रमेण च जगति वार्ताक्रमः अपि संसरति। एतमेव साप्ताहिकं प्रवाही वार्ता माध्यमेन। प्रधानमन्त्री नरेन्द्र मोदी बुधवासरे तिरुचिरापल्ली इत्यत्र अन्ताराष्ट्रिय विमानपत्तने नवनिर्मितं टर्मिनल भवनम् उद्घाटितवान्। एतत् 11,000,कोट्यधिकरूप्यकैः विकसितम्। एतस्य च नूतनान्ताराष्ट्रिय भवनस्य वार्षिकी यात्रिक्षमता 44 अस्ति। हर्षोल्लासेन देशे आचरितः 24,200तमः नूतनः वर्षः। दिने भारतीयान्तरिक्षानुसन्धान संघटनेन एक्स-रे पॉलिरीमीटर सैटेलाइट एक्सपोसेट इति उपग्रहः सफलतया प्रक्षेपितः। एतत् भारतस्य प्रथमं पॉलिरीमीटर अर्थात् प्रकाशीयावर्तनमापकाभियानमस्ति। एक्स-रे इति प्रक्रिया स्रोतसां इत्येतस्य च गूढरहस्योद्घाटने क्रियेत सहायताम्। भारतीयान्तरिक्षानुसन्धान संघटने वासरे स्वीय प्रथमं सौराभियानम् आदित्य L1 इत्येतत् अन्तिमकक्षायां स्थापितम्। लैग्रेंज 1 इत्यस्य बिन्दुमध्ये ऑर्बिट कक्षातः एषः उपग्रहः करिष्यति सूर्यस्य अध्ययनम्। विदेशमन्त्री डॉक्टर S जयशंकर नेपालयात्रायाम् आसीत्। भारतस्य अनुदान सहायता द्वारा निर्मितायाः पुनर्निर्माण परियोजनायाः कृतवान् उद्घाटनम्। भारतेन नेपालेषु क्षेत्रेषु पुनर्निर्माणाय 100 कोटिमितः राशिः उद्घोषितः। शैत्यप्रकोपः अनुवर्तमानः। ऋतुविज्ञान विभागेन शनिवासरे केषुचित् राज्येषु दिवसद्वयं यावत् नारङ्गवर्णीय सञ्चेतना, अत्यन्तं नीहारस्य अपि सञ्चेतना। संस्कृतभाषायाः प्रतिष्ठितायाः सुधर्मा दैनिकवार्तापत्रिकायाः नूतन दिनदर्शिन्याः लोकार्पणम् अभवत्। दिनदर्शिन्याः लोकार्पणं मैसूरु महाराजः श्री यदुवीरकृष्णदत्त चामराजः ओडयेर् वर्यः कृतवान्। सभायाः अध्यक्षं विदुषा HV नागराजवर्येण निर्व्यूढम्। मैसूरु सांसदः प्रतापसिंह अत्रावसरे उपस्थितः जातः। जनवरी मासस्य 5 दिनाङ्के योगदा सत्संग सोसाइटी इत्यस्याः संस्थापकस्य परमहंस योगानन्दस्य जन्म जयन्त्यवसरे नोएडा स्थिते आश्रमे क्रियायोग पाठमालायाः नूतनस्य हिन्दी संस्करणस्य अभवत्। हिंदी भाषायां प्रकाशितस्य एतस्य नूतन संस्करणस्य विमोचनं योगदा सत्संग सोसाइटी इत्यस्याः संस्थायाः वरिष्ठ स्वामी ईश्वरानंद गिरिः अकरोत्। लेबनान इत्येतं यावत् प्राप्तः इस्राएल हमास संघर्षः। बैरूत इत्यत्र हमास स्थले इस्राएल देशस्य आक्रमणे हमासस्य उपप्रमुखं सालेह अल अरौरी इत्येतं समेत्य
विवृताः आसन्। हिजबुल्ला प्रमुखः हसन नसरुल्ला इत्यसौ उक्तवान् यत् हमास नेतुः सालेह अल अरौरी इत्यस्य हत्यायाः यदि न स्वीकृतः चेत् लेबनान देशस्य मानमर्दनम् इव भविष्यति। भारत ऑस्ट्रेलिया महिला 20-20 श्रृंखलायाः प्रथमस्पर्धा भारतीयदलेन 9 विजिता। मुम्बई स्थिते DY पाटिल क्रीडाङ्गणे दलेन पणकं विजित्य कन्दुकक्षेपणस्य निर्णयः स्वीकृतः आसीत्। ऑस्ट्रेलिया दलेन स्पर्धायाम् 41 अंकाः समर्जिताः। तत्रैव भारतीयदलम् एकस्तोभहानिपुरस्सरं लक्ष्यं पूरितवत्। प्रवाहि वार्तानाम् केन्द्रज प्रभागे एव अस्ति क्रमः वृत्तप्रस्तुतेः। वृत्तं च अस्ति अद्य श्रीरामधाम्नि अयोध्या नगरे आधारितम्। तत्र भगवतः प्राणप्रतिष्ठायाः पूर्वं नैकानि विकासकार्याणि सन्ति क्रियमाणानि। यास्यामि यत्रासौ वर्तते लक्ष्मण अयोध्या तं विनायोध्या सायोध्या यत्र राघवः। भारतस्य रोमे रोमे रमते प्रभुः श्रीरामः। पुरुषोत्तमः श्रीरामः भगवत्स्वरूपः रामः सनातनस्य आदर्शरूपः प्रभुः श्रीरामः। एतस्य एव भगवत्स्वरूपस्य प्रभुः श्रीरामस्य बालस्वरूपस्य यदा 24-तमवर्षे जनवरी मासिके 22 दिनाङ्के अयोध्यानगरे विधास्यते प्राणप्रतिष्ठा, भारताय भारतस्य संस्कृत्यै अथ सकले अपि भूभागे निवसद्भ्यः सनातनधर्मावलम्बनेभ्यः श्रीरामानुयायिभ्यः श्रद्धालुभ्यः भवेत् सः दिनाङ्कः ऐतिहासिकः, अद्भुतः, अविस्मरणीयः। ततः पूर्वं तु सनातन संवलिता त्रेतायुग संकल्पना समाना सज्जिता क्रियमाणा अस्ति सरयू नदी तटे स्थिता भव्या च भगवतः श्रीरामस्य जन्मभूमिः अयोध्या नगरी। प्राचीन काल में अयोध्या नगरी कैसी थी, इसका वर्णन खुद महर्षि वाल्मीकि जी ने विस्तार से किया। उन्होंने लिखा है, कोसलो नाम मुदितः भीतो पदो महान निविष्ट सरयू तीरे प्रभुत। देशस्य सांस्कृतिक धार्मिक राजधान्याम् अयोध्या नगर्यां प्रभोः श्रीरामस्य नयनाभिरामं तीर्थस्थलीयं मन्दिरं नयनगोचरीकर्तुं जगतः रामभक्तवत्सलाः तथा सारल्येन एव समागच्छेयुः। तदर्थं तत्र अयोध्या नगरे अनेकानि परियोजना कार्याणि सन्ति प्रवर्तमानानि। नातिचिरमेव प्रधानमन्त्री नरेन्द्र मोदी तत्र रामजन्मभूमौ नगरे अयोध्याधाम जंक्शन इति रेलस्थात्रस्य उद्घाटनं समाचरितवान्। तावत् मोदी तत्र रामजन्मभूमौ भारतीय संस्कृति समन्वितस्य महर्षि वाल्मीकि अन्ताराष्ट्रीय मानपत्तनस्य अपि उद्घाटनं विहितवान्। श्रीरामाभिज्ञान संभृतां सनातन परंपरा समन्वितां नित्यं तां प्राप्तवतीं रामजन्मभूमिम् अयोध्यां विलोक्य श्रद्धान्विताः श्रद्धालवः महत् उत्साहिनः सन्ति। जन्मभूमौ अयोध्यानगर्यां श्रीराम मंदिर निर्माण कार्यं यदा सम्पत्स्यते तदा सकल
भक्तवत्सलाः रामरूपदर्शनार्थम् अयोध्यानगरीं यास्यन्ति। सकले अपि विश्वे भारतीय सनातन संस्कृतेः एकम् अद्भुतं उद्यानं प्रसरिष्यति। इदमित्थं च निर्माणाधीनं प्रभु श्रीरामस्य महामन्दिरम् एतत् भारतीय संस्कृति सभ्यतायाः प्रचार प्रसारे नूनमेव महत्वपूर्णां भूमिकां निभालयिष्यति। वार्तावलीवृत्तं डीडी न्यूज़। जयतु जयतु भव्या दिव्या च अयोध्या नगरी श्रीराम भक्ताः। आम्, अधुना समयः आगतः त्रिज्या प्रभागस्य। वार्तावल्याः त्रिज्या प्रभाग संवादातिथिः अस्ति देहली स्थितस्य श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विश्वविद्यालयस्य उपाचार्या प्रोफेसर सुजाता त्रिपाठी वर्या। नमस्कारः महोदये, वार्तावली कार्यक्रमायाः हार्दिकं स्वागतं करोमि। धन्यवादः, नमस्कारः। महोदये, सर्वादौ तु एतत् ज्ञातुमिच्छामि, संस्कृताध्ययनम् अध्यापनं च प्रति कथं रुचिमती सञ्जाता, तद्विषये कृपया अस्माकं दर्शकान् बोधयतु। अनेन मञ्चमाध्यमेन भवत्या सहयोगेन संस्कृतविषये मया चर्चा कृता। अहम् आत्मनः सौभाग्यं मन्ये। तत्र प्रथमतः अहं निवेदयामि तत्र यत् मम परिवारः संस्कृतपरिवारः आरम्भतः आसीत्। मम पितामहः आचार्य रमाकान्त महाभागः आसन्। यै दयानन्दचरित महाकाव्यं प्रभृति अनेके ग्रन्थाः रचिताः। पितृचरणाः प्रोफेसर वाचस्पति उपाध्यायः आसन्। एषां समग्रमपि जीवनं संस्कृतम् एव आसीत्। अतः तेषाम् उपदेशेन संस्कृताध्ययने मम अभिरुचिः जाता। तेषां कृपया एव अद्यापि मम प्रयासः प्रायः संस्कृताध्ययने एव समर्पितो अस्ति। अस्तु महोदये, तावत् एतदपि ज्ञातुमिच्छामि यत् नूतन राष्ट्रीय शिक्षा नीतौ तत्र संस्कृतम् अधिकृत्य किम् आवश्यकं परिवर्तनं जातमस्ति, अथ तदनुसारं भवतीभ्यः कथं पाठ्यक्रमेषु कथं परिवर्तनं समाचरितम्, अथ तेन पाठ्यक्रमे परिवर्तनेन छात्राः कथं लाभान्विताः भवन्ति इति वदतु कृपया। यद्यपि संस्कृत भाषा सरला भावबोधिनी वर्तते, तत्र बहवः ग्रन्थाः वर्तन्ते। तत्र विभिन्नाः विषयाः महता समारम्भेन विचारिताः सन्ति। तेषाम् अध्ययनार्थं अपेक्षते, अधिकः समयश्च अपेक्षते, क्वचित् काठिन्यमपि उपलभ्यते। अतः तेषां सरलतया ज्ञानार्थं समयानुरूपं पाठ्यक्रमस्य किमपि विशिष्टं स्वरूपं परिकल्पनीयम् आसीत्। तर्हि तदेव अस्माभिः सर्वविधस्य ज्ञानस्य समावेशार्थं नवीनः पाठ्यक्रमः राष्ट्रीय नूतन शिक्षानीतौ संस्थापितः। अतः अस्य परिणामः वर्षद्वये अवलोकितः यत् अनेन पाठ्यक्रमेण छात्राणां ज्ञानस्य अतीव विकासः अवलोकितः। सर्वकारेण आयोजितः बहव्यः प्रतियोगिता परीक्षा उत्तीर्णैः कृताः, तथा च विषयाः छात्रैः परिशीलिताः अपि। तेन अन्ताराष्ट्रीय विषयेषु अपि ज्ञानं संवर्धितम् इति मया अनुभूतम्। अतीव शोभनम् अस्ति एतत् दृष्ट्या। छात्राणां कृते एषः पाठ्यक्रमः लाभप्रदः अस्ति इति कथमपि एकमपि उदाहरणम् अस्ति। तर्हि एव अन्तर्विषयः छात्रैः परिशीलिताः सन्ति। तत्र अन्ताराष्ट्रीयविषयेषु अपि तेषां ज्ञानम् इति अनुभूतम् अस्ति। अस्तु, इतः पूर्वम् अन्तर्गते अन्ताराष्ट्रीयविषयेषु अपि तेषां ज्ञानं संवर्धितं जातः। अस्तु महोदये, बहु शोभनम्। आधुनिके काले उत उदीयमाने भारते प्रतिभावानां छात्राणाम् उत यूनां कृते
अत्र संस्कृतस्य कः लाभः अस्ति, संस्कृतं कथम् अर्हति इति छात्राणां मनसि, अभिभावकानां मनसि अपि एषः विचारः समायाति। तर्हि तदर्थं किं चिन्तयति? बहु शोभनम्, अतीव प्रासङ्गिकः प्रश्नः। यूनां कृते आधुनिककाले समाजे बहुधा अवलोक्यते लता, यत् धनिको अपि जनाः अपेक्षानुसारं सुखपूर्वकं जीवनं न यापयति अद्यत्वे। कश्चित् पुत्रादिकं समीचीनं न भवति, कश्चित् स्वास्थ्यं समीचीनं न भवति च, सत्सु अपि सुख साधनेषु ते प्रायः दुःखयुक्ता एव परिलक्ष्यन्ते। तेषां कश्चित् भौतिकः उपायः समर्थो न भवति येन तेषां दुःखविमोचनं भवेत्। दुःख एव परं सुखम्। अतः तेषां सम्यक् सुखीकरणार्थं संस्कृत साहित्ये निहितं यत् आख्यानं तदेव उपयोगी भवति। तत्तु संस्कृत साहित्य अधीनम् एव भवति। रामायणं, गीता, महाभारत आदीन् च प्रत्यक्षं विलोक्यते। स्वास्थ्यदृष्ट्या अपि आयुर्वेदशास्त्राणां तत्र नैके दृष्टान्तः सन्ति। युवां कृते चित्ताकर्षकाः भवन्ति। आयुर्वेद शास्त्रस्य गुरुशिष्य संवादस्य अयं प्रसंगः सर्वथा उपयुक्तम् अस्ति। शिष्यः पृच्छति, कः अरुक्, कौन निरोगी है, कः अरुक्, को रुक् इति प्रसंगः अस्ति। तदा उत्तरयति, हित भुक्, मित भुक्, ऋतु भुक्। यदि वयम् इमं सततम् अनुसरामः लता, तर्हि आरोग्यपूर्णं जीवनं लभामहे। आरोग्यमेव परमं सुखम्। अतः सर्वासु अवस्थासु संस्कृताध्ययनं हितकारी वर्तते। तस्य यदि आरम्भतः अभ्यासः विधीयते तर्हि बाल्यकालात् वृद्धावस्थापर्यन्तं संस्कृतम् अपरिहार्यं भवति। अतः मम निवेदनम् अस्ति यत् सर्वैः संस्कृतं पठनीयं सुखार्थम्। अस्तु, आजीविकोपार्जनार्थं तु संस्कृतम् अस्ति एव। तत्र भवती एतदपि वदति यत् सन्तोषाय, मनसः सुखाय प्राप्त्यर्थमपि संस्कृतं लाभप्रदं भविष्यति, अतः संस्कृतं पठनीयमिति। तत्र ज्ञातुमिच्छामि यत् संस्कृताध्ययने रतेभ्यः छात्रेभ्यः, संस्कृतानुरागिभ्यः च जनेभ्यः तत्र संस्कृताध्ययनाय भवती किं सन्देशं प्रदास्यति इति कृपया वदतु। विना गीतां, विना रामायणं कथां, विना कविं कालिदासं भारतं भारतं नहि। संस्कृत भाषा विश्वस्य सर्वासु भाषासु प्राचीनतम भाषा अस्ति। बहु शोभनम्। संस्कृत भाषा विश्वस्य सर्वासु भाषासु प्राचीनतम भाषा अस्ति। वेदाः, भगवद्गीता समस्तमपि प्राचीनं साहित्यं संस्कृत भाषायामेव विरचितम् अस्ति। सत्यम्। यथा चरक सुश्रुतयोर आयुर्वेदः, भारद्वाजस्य विमानशास्त्रं, कणादस्य परमाणुविज्ञानं, गौतमस्य तर्कविद्या, शुल्बसूत्राणां ज्यामिति विज्ञानम्, आर्य ज्यामिति विज्ञानं, खगोलशास्त्रम् इत्येवम् आदीनि अनेकानि विज्ञानानि शास्त्राणि च संस्कृत भाषायामेव उपनिबद्धानि। अद्यापि राजनीतिविषये, शास्त्रतन्त्रविषये च कौटिल्यस्य शास्त्रं, मनुस्मृतिश्च मार्गप्रदर्शके स्तः। अतः आधुनिक ज्ञान विज्ञानम्, अर्थशास्त्रं, गणितम् इत्यादि मम निवेदनम् अस्ति इति। सर्वे विषयाः संस्कृतशास्त्र ग्रन्थान् आधारीकृत्य अध्ययनं च विधेयं। यतः यत् किमपि ज्ञानं स्यात् परमार्थिकं भवेत्, प्रामाणिकं भवेत्, उपकारकं च भवेत्। अहं चिन्तयामि यत् संस्कृत भाषायाः अध्यापनम् आरम्भतः एव, अर्थात् एव कक्षातः एव कर्तव्यं, यत् संस्कृतस्य निभ्रान्तं पुष्कलं ज्ञानं च भविष्यति। संस्कृत भाषा न केवलम् उच्चारणे सर्वोत्कृष्टा, अपि तु मधुरा दिव्या च। इदं विशेषतः ध्यातव्यं यत् संस्कृत मंत्रोच्चारणेन ध्वनिनां च सम्यक् परिशोधनं भवति।
रक्तसञ्चारः भवति। अतः स्वास्थ्यदृष्ट्या अपि इयं भाषा अपेक्षिता वर्तते। महामृत्युञ्जय मन्त्रः सर्वत्र प्रसिद्धः वर्तते। पाश्चात्यदेशेषु अपि मन्त्रोच्चारण अभ्यासः प्रथमकक्षातः एव कार्यते स्थानेषु विद्यालयेषु च। इयं भाषा सर्वहिताय वर्तते। अतः सर्वैः अपि अस्याः अभ्यासः करणीयाः। तत्र वसुधैव कुटुम्बकं ध्येयवाचं वर्तते। तथा च यत्र विश्वं भवति एकनीडम् इति अस्माकं ऋषीणां प्राचीनः सन्देशः अपि। वयं मन्यामहे संस्कृतविद् संस्कृतो भवति, संस्कृतविद् संस्कृतो भवति, यश्च दैववाचम् अधीते स देव एव भवति। केनचित् सत्यमेव उक्तं, नररूपेण विहरन्ति महीतले ये व्याकरण संस्कार प्रतिपन्न मुखाः नर। धन्यवादः। अस्तु महोदये, भवती अत्र सन्देशं प्रयच्छति छात्र यत् ते संस्कृतं तु पठन्तु एव, तेन सह संस्कृतस्य सम्भाषणमपि कुर्वन्तु इति। एषः भवत्याः सन्देशः। तत्र वार्तावली कार्यक्रमाय भवती समयं कल्पितवती, तदर्थं भवत्यै भूरिशः धन्यवादः समर्पयामि। नमस्कारः। नमस्कारः, धन्यवादः। ज्ञानप्रदः आसीत् एषः संवादः। दर्शकाः, एवमेव नित्यं वयं त्रिज्याप्रभागे विशिष्टजनैः संवादं विधाय ज्ञानस्य परम्परां परिवर्धयामः। दर्शकाः, संगीतम् अस्माकं जीवनं सुखमयं च करोति। एतदर्थमेव वार्तावली दलं भवतां मनोविनोदाय प्रतिसप्ताहं संगीतनिर्झरी भिन्नस्तोत्राणि किं वा संस्कृतगीतानि प्रस्तौति। आम्, एतस्मिन् अंके शृणुमः माधवी अन्वितं महर्षि वेदव्यास रचितं श्री रामाष्टकम् एतत्। प्रिय वीक्षकाः, भवदीयानि प्रतिस्पन्दनानि प्रतीक्ष्यन्ते अस्माभिः इति तु भवन्तः जानन्ति। अतः प्रार्थयामहे यत् भवन्तः नित्यं प्रतिक्रियाः प्रेषयन्तु। अनेन निवेदनेन सह अधुना वार्तावल्यङ्कम् उपसंहरामः। प्रयामः च आगामिनम् अङ्कं भवत् समक्षम् आनेतुम्। शुभं भवतु, मङ्गलं भवतु, नमो नमः।